एकादश स्कंदः अथाष्टादशोऽध्यायः 18th chapter from sloka 1. श्री भगवानुवाच वनं विविक्षुः पुत्रेषु भार्यान्यस्य सहैव वा वन एव वसेच्छन्तः तृतीयं भागमायुषः श्री भगवानुवाच वनमेक्षपुत्रेषु भार्यान्यस्य सहैव वा वन एव वसेच्छन्तः तृतीयं भागमायुषः कन्दमूलफलैर्वैन्यैः मेध्यैर्वृत्तिं प्रकल्पयेत् कंदमूलफलैर्वन्यैः मेध्यैर्वृत्तिं प्रकल्पयेत् वसीतवल्कलं वासः तृणपर्णाजिनानि च केशरोमनकश्मश्रुमलानि बिभ्रियादतः न दावेदप्सु मज्येत त्रिकालं स्थण्डिलेशयः ग्रीष्मेतप्येत पञ्चाग्नीन् वर्षास्वासारषाज्जले आकण्ठमग्नः शिशिरे एवं वृत्तस्तपश्चरेत् अग्निपक्वं समश्नीयात् कालपक्वमथापि वा उलूखलाश्वकुट्टो वा दन्तोलूखल एव वा समश्नीया कालपक्वमथापि वा
सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणम् स्वयं सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणम् स्वयं सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणम् देशकालबलाभिज्ञः नादधीतान्यदाहृतम् देशकालबलाभिज्ञः नादधीतान्यदाहृतम् देशकालबलाभिज्ञः नादधीतान्यदाहृतम् स्वयं सञ्चिनुयात् सर्वम् आत्मनो वृत्तिकारणम् देशकालबलाभिज्ञः नादधीतान्यदाहृतम् पन्येश्चरुपुरोडाश्रीः निर्वपेत् कालचोदितान् न तु श्रौतेन पशुना मां यजेत वनाश्रमे श्रौतेन पशुना मां यजेत वनाश्रमे श्रौतेन पशुना मां यजेत वनाश्रमे मन्येस्तरुपुरोडाश्रीः निर्वपेत् कालचोदितान् न तु श्रौतेन पशुना मां यजेत वनाश्रमे अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् चातुर्मास्यानि च मुनेः आम्नातानि च नैगमैः चातुर्मास्यानि च मुनेः आम्नातानि च नैगमैः चातुर्मास्यानि च मुनेः आम्नातानि च नैगमैः अग्निहोत्रं च दर्शश्च पूर्णमासश्च पूर्ववत् चातुर्मास्यानि च मुनेः आम्नातानि च नैगमैः एवं शीर्णेन तपसा मुनिर्धमनि सन्ततः एवं शीर्णेन तपसा मुनिर्धमनि सन्ततः एवं शीर्णेन तपसा मुनिर्धमनि सन्ततः मां तपोमयमाराध्य ऋषिलोकादुपैति माम् कृत्सतश्चीर्णं तपो निःश्रेयसं महत् कामाय अल्पीयसे युञ्ज्याद्बालिशः कोपरस्ततः कामाय अल्पीयसे युञ्ज्याद्बालिशः कामाय अल्पीयसे युञ्ज्याद्बालिशः कोपरस्ततः यस्ते तत्कृतश्चेनं तपो निःश्रेयसं महत् कामाय अल्पीयसे युञ्ज्याद्बालिशः कोपरस्ततः यदासौ नियमे कल्पो जरया जातवे पथुः यदासौ नियमे कल्पो जरया जातवे पथुः यदासौ नियमे कल्पो जरया जातवे पथुः आत्मनि अग्निं समारोप्य मच्चित्तोऽग्निं समाविशेत् आत्मनि अग्निं समारोप्य मच्चित्तोऽग्निं समाविशेत्
आत्मनि अग्नि समारोप्य क्षितितोऽग्निं समाश्रयेत् यदा सोऽनियमे कल्पोऽचरया तदेवतो आत्मनि अग्निं समारोप्य क्षितितोऽग्निं समाश्रयेत् यदा कर्म विपाकेषु लोकेषु निरयात्मसु यदा कर्म विभागेषु लोकेषु निरयात्मसु यदा कर्म विभागेषु लोकेषु निरयात्मसु विरागो जायते सम्यग्न्यस्ताग्निः प्रव्रजेत् ततः विरागो जायते सम्यग्न्यस्ताग्निः प्रव्रजेत् ततः विरागो जायते सम्यग्न्यस्ताग्निः प्रव्रजेत् ततः यदा कर्म विभागेषु लोकेषु निरयात्मसु विरागो जायते सम्यग्न्यस्ताग्निः प्रव्रजेत् ततः इष्ट्वा यतोपदेशं मां दत्त्वा सर्वस्वं ऋत्विजे अग्ने स्वप्राण आवेश्य निरपेक्षः परिव्रजेत् विप्रस्य वै संन्यसतो देवादारादिरूपिणः विघ्नान् कुर्वन्त्ययं अस्मान् आक्रम्य समियात् परम् विप्रस्य वै संन्यसतो देवादारादिरूपिणः विघ्नान् कुर्वन्त्ययं अस्मान् आक्रम्य समियात् परम् बिभ्रयाचे मुनिर्वासः कौपीनाच्छादनं परम् त्यक्तं न दण्डपात्राभ्याम् अन्यत् किञ्चित् अनापदे दृष्टिपूतं न्यसेत्पादं वस्त्रपूतं पिबेत् जलम् सत्यपूतं वदेत् वाचं मनःपूतं समाचरेत् सत्यपूतं वदेत् वाचं मनःपूतं समाचरेत् सत्यपूतं वदेत् वाचं मनःपूतं समाचरेत् दृष्टिपूतं न्यसेत्पादं वस्त्रपूतं पिबेत् जलम् सत्यपूतं वदेत् वाचं मनःपूतं समाचरेत् मौनानिहानिलाया मादण्डादेहचेतसाम् न ह्येते यस्य सत्यङ्ग वेणुभिर्न भवेद्यतिः
भिक्षां चतुर्षु वर्णेषु विगर्ह्यान् वर्जयन् चरेत् सप्तागारान् असङ्क्लिप्तान् तुष्ये लब्धेन तावता बहिर्जलाशयं गत्वा तत्रोपस्पृश्य वाग्यतः विभज्य पावितं शेषं मुञ्जीता शेषमाहृतम् एकश्चरेन् महीमेता निस्सङ्गः संयतेन्द्रियः आत्मक्रीड आत्मरत अपवान् समदर्शनः श्री हरये नमः।